श्रीनारायणकवचम्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडान्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम्। भगवंस्तन्ममाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाशृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदन्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वोः उदरे ह्यद्यथोरसि मुखे शिरस्यानुपूर्वाद् ओङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा। करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यगुष्ठपर्वसु न्यसेद्धृदय ओङ्कारम् विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये अणकारं शिखया दिशेत्। वेकारं नेत्रयोर्युञ्ज्यात् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नम इति। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतम् विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षाम् न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः। जलेषु मां रक्षतु मत्स्यमूर्तिः यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटु वामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयूथपारिः। विमुञ्चतो यस्य महाट्टहासम् दिशो विनेदुर्न्यपतंश्च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः। रामोद्रिकूटेष्वथ विप्रवासे स लक्ष्मणोऽव्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवात् हयशीर्षा मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात्। कल्किः खलेः कालमतात् प्रपातु धर्मावनायोरुकृतावतारः। माम् केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः। नारायणः प्राह्ण उदात्तशक्तिः मध्यन्दिने विष्णुररीन्द्रपाणिः। देवोपराह्णे मधुहोग्रधन्वा सायम् त्रिधामावतु माधवो माम्। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः। दामोदरो व्यादनुसन्ध्यम् प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रम् युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तम्। दन्दग्धिदन्धग्ध्यरिसैन्यमाशु कक्षम् यथा वातसखोहुताशः। गदेश निस्पर्शन विस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितप्रियासि। कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारीन्। त्वम् यातु धानप्रमथ प्रेतमातृ पिशाच विप्रग्रह घोरदृष्टीन्। दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन्। त्वम् तिग्मधारासि वरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि। चक्षूंषि चर्मञ्छतचन्द्रछादय द्विषामघोनाम् हर पापचक्षुषाम्। यन्नो भयम् ग्रहेभ्यो भूत केतुभ्यो नृभ्य एव च। सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्योऽंहोभ्य एव वा। सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयम् सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्तोभच्छन्दोमयः प्रभुः। रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेन स्वनामभिः। सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः। बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानाम् विकल्परहितस्वयम् भूषणायुधलिङ्गाख्या धत्ते शक्ति स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः। प्रहापयन् लोकभयम् स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातम् वर्म नारायणात्मकम्। विजेष्यस्यञ्जसा येन दंशितो सुरयूथपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा। पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते। न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित्। इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः। योगधारणया स्वाङ्गम् जहौ समरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिः वृतो यत्र द्विजक्षयः। गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः। सवालखिल्यवचनात् अस्थीन्यादाय विस्मितः। प्रास्य प्राची सरस्वत्याम् स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच। य इदं शृणुयात् काले यो धारयति चादृतः। तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः। त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्।